संस्कृतप्रियाः दर्शकाः विश्वसंस्कृतदिवससमायोजनात् परं संस्कृतसप्ताहस्य अनुषङ्गेण अनेके गणमान्याः संस्कृतं स्वविचारान् प्रस्तुवन्तः सन्ति। उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः तावत् भारतीयज्ञानपरम्परामाहात्म्यदृष्ट्या संस्कृतस्य अध्ययनशोधाद्यनिवार्यतां सबलं निरूपितवान्। संस्कृत भाषा भारतीय ज्ञान परंपराया भारतीय संस्कृते च आधारभूता अस्ति। भारतीय संस्कृते संरक्षणार्थं संस्कृत भाषाया अध्ययनम् अतीव आवश्यकम्। अस्मिन् सप्ताहे वयं संस्कृतस्य महत्त्वं स्मरान् संस्कृतवाङ्मयस्य अमृतधाराया च अनुभवं कुर्मः। विद्यालयेषु गृहेषु सर्वत्र संस्कृतस्य प्रचारं कुर्मः। संस्कृतशिक्षाया विकासाय राज्य सर्वकारः सदा तत्पर अस्ति। अयं सप्ताहः न केवलम् उत्सवः अपितु संस्कृत संजीवनस्य आरम्भः अस्ति। अनेके प्रसिद्धाः अभिनेतारः अपि संस्कृतेन परोक्षापरोक्षतः प्रभाविताः प्रेरिताः अपि समये समये संस्कृतप्रशंसां कुर्वन्ति। तावत् कालीन भैया इत्यादि पात्राणां माध्यमेन स्वीयोत्कृष्टाभिनयकौशलेन सर्वत्र श्लाघितः श्रेष्ठः अभिनेता पंकज त्रिपाठी अपि संस्कृतश्लोकान् उच्चारयन् संस्कृतसप्ताहसमायोजने संस्कृतप्रियेषु जनेषु विशेषोत्साहं समुत्पादितवान्। नमस्ते, सुप्रभातम। जयतु संस्कृतम जयतु भारतम भवतु भारतम विश्व पोषकम। पठामि संस्कृतम नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृत मातरम्। तावत् संस्कृतसप्ताह समायोजनस्य ऐषमः क्रमे प्रसिद्धः क्रिकेट क्रीडकचरः भूतपूर्वः भारतीयदलनायकः च अनिल कुम्बलेः अपि सपत्नीकः संस्कृतया वाचा एव संस्कृतविषये सर्वान् उद्बोधितवान्। वस्तुतः संस्कृतभारत्या एतस्मिन् क्रमे अनेके विशिष्टाः जनाः संस्कृतं प्रति विशिष्य प्रेरिताः सन्ति। तेषु एव जनेषु अनिल कुम्बलेः अथ तस्याः पत्नी चेतना कुम्बले इत्यसौ च विशिष्य अन्तर्भवतः। तावत् कुम्बले दम्पती निवेदितवान् विचारान् श्रुत्वा ज्ञात्वा च संस्कृतसप्ताहसमायोजनप्रसङ्गे संस्कृतविषये विशिष्य जनजागरणं जायेत इत्युद्देश्येन तदेव चलच्चित्राङ्कनं वयं सर्वेभ्यः संस्कृतानुरागिभ्यः प्रदर्शयामः। सर्वेभ्यः नमस्कारः। सर्वेभ्यः विश्वसंस्कृतदिनस्य संस्कृतसप्ताहस्य च हार्दाः शुभकामनाः। संस्कृतभाषा ज्ञानभाषा अस्ति, किन्तु बहु कठिना नास्ति। स्वल्पेन प्रयत्नेन वयं संस्कृतेन सम्भाषणं कर्तुं शक्नुमः। संस्कृतम् अस्माकम् अभिमानस्य विषयः। संस्कृतेन भारतस्य एकात्मता रक्षिता भवति। अस्माकं परम्पराम् अवगन्तुं संस्कृतम् अनिवार्यम्। मेधाशक्तिः स्मरणशक्तिः च संस्कृतेन वर्धते। अतः सर्वे अपि संस्कृतस्य अध्ययनम् अवश्यं कुर्वन्तु इति निवेदनम्। अधुना तु पठनार्थं बहवः उपायाः सन्ति। तेषाम् उपयोगं कुर्मः चेत् महान् लाभः भविष्यति। वदतु संस्कृतं, जयतु भारतं, जयतु संस्कृतं विश्वपोषकम्। संस्कृत दिवस सप्ताह माहात्म्य पुरस्करणादि संदर्भे न केवलं भारतीयाः प्रत्युत वैदेशिकाः अपि न कथमपि पृष्ठवर्तिनः। अत्र क्रमे विदेशस्थानां भारतवंशजानाम् अपि वैशिष्ट्यं। तावत् तेषु एव एकतमः ऑस्ट्रेलिया देशस्थः भारतवंशजः वार्तावार्तावल्योः संस्कृतप्रसारणवैशिष्ट्यमपि शुभकामना प्रसङ्गे प्रस्तुतवान्। इयं संस्कृतवार्ता संस्कृतेन अस्मान् ऑस्ट्रेलिया देशे स्थितान् संस्कृतानुरागिणः भारतात् संयोजयति। यथा अतीतेषु वार्तावली अस्मान् नन्दयति स्म, तथा भविष्ये अपि नन्दयतु। संस्कृतं जननी भूत्वा धारयत्यखिलं जगत्। संस्कृताद् एव सम्पृक्ता वयं भारतवंशजाः।